harder than just doing it. No. Just that. So how good one is doing it? I'm Corona speaking. Us. अनुस्वार धर्म हाँ धर धर ना ऊपर ही ना अस्तु चिंता मत ओ हाँ एवं वचन अस्ति अतः अस्तु अनुस्वार पीस्वार किमर्थम तदर चिंता मत शुक्लाम बराम धर्म एक खलु अनुस्वार बताइए वी अनुस्वार बताइए नमकारा शिशि अगर ये तत्र पद दो हैं मस्ती की बात बताइए ना शुक्ल शशि वर्ण चतुर्भुजम् प्रसन्न वदनम् ध्याये शान्तयेत् एवं वयं पश्यामः अस्तु इदानीम् एतद् अमुं श्लोकं वयं लिखितवन्तः अत्र पश्यामः कति अक्षराणि सन्ति इति अस्य श्लोकस्य अक्षराणां किञ्चन विभागः अत्र कृतः तत् सम्यक् अस्ति वा इति पश्यामः अत्र प्रत्येकः विभागः श्लोकस्य प्रत्येकः विभागः पादः इत्युच्यते अत्र प्रथमपादे कति अक्षराणि सन्ति एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट अष्टक्षराणि सन्ति नाम अष्टस्वराः सन्ति कति स्वराः सन्ति इति प्रश्नः प्रथमपादे अष्टस्वराः सन्ति द्वितीयपादे कति सन्ति एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट अष्ट सन्ति तृतीयपादे एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट अष्ट सन्ति अन्तिमे पादे एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट अष्ट सन्ति खलु एवं प्रत्येकस्मिन् पादे यदा अष्टाक्षराः एव सन्ति अष्टस्वराः एव भवन्ति तस्मादेव साक्षात् किञ्चन सौन्दर्यम् उद्भवति अहं किमपि एवमेव विभागं कृत्वा वदामि चेत् शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजम् अत्र यत्र विरामः भवति विरामं स्थापित्वा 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 वदामि चेत् तत्र किञ्चन रेग्युलारिटि भवति समत्वं भवति तस्मादेव किञ्चन सौन्दर्यं भवति इदानीं वेदमन्त्राणि पश्यामश्चेत् तत्रापि एवमेव उदाहरणाय गायत्रीमन्त्रं वा स्वीकरोतु ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् पादत्रयम् अस्ति तस्मादेव किञ्चन सौन्दर्यं भवति एवं अतः एव पद्यरचनायां अक्षरसमत्वं वा किञ्चन समत्व अन्यविधमपि समत्वं भवति अक्षरसमत्वम् अतः एव बहु अन्विष्टम् अस्माभिः इष्टम् अस्ति इदानीं वयम् अत्र प्रश्नः भवान् उक्तवान् तत्र पादत्रयमस्ति यत्र पादस्य परिभाषा न तत्र गायत्रीमन्त्रे किन्तु पादसदा चत्वारः एव खलु तत्र श्लोकस्य अतः एव तर्हि पादस्य अत्र परिभाषा संज्ञा का अत्र पादः नाम किं पादः नाम श्लोकस्य विभागः ओ तर्हि चतुर्षु भागेषु एकः भागः पादः इति न चिन्तनं तथा केषाञ्चन छन्दसां पादद्वयं भवति केषाञ्चन पादत्रयं भवति अधिकतमानां छन्दसां पादचतुष्टयं भवति अनेन उच्चारणसौलभ्यं भवति भवत्सु कश्चित् डिविश्ड् इति सीरियल् आगच्छत् आसीत् कश्चित् जानाति वा राम् आडियन्स् अस्ति अत्र
कश्चिद् तत्र मायाविनी भवति, मायाविनां जाते उद्भूता काचित् सामान्यजगति वसन्ती अस्ति, सा सर्वदा यदा यदा म्याजिक् करोति, मायां कार्य करोति, तदा किञ्चन एवमेव पद्यं वदति. अतः एव अथवा हेरी पाटर् मध्ये किञ्चित् तावत् न किञ्चित् भवति, तत्रापि लिमरिक् सदृशं वदन्ति. यथा ते तेषां तादृशं मन्त्रवचने यादृशी श्रद्धा आसीत् प्रायः अस्माकमपि पूर्वजानां तथैव स्यात्. अतः एव श्लोकानां प्राधान्यं दृश्यते. ते अपि अनेन माया भवति इति किञ्चन अद्भुतं भवति इति तेषां किञ्चन कल्पना आसीत्. इदानीं न केवलं संस्कृते, अन्यासु प्राचीनभा सर्वासु भाषासु, नाम नार्स् एपिक्स् सागास् पश्यन्ति चेत् तत्रापि मीटर् भवति, आङ्ग्ल प्राचीन आङ्ग्लभाषायामपि मीटर् भवति, सर्वत्रापि भवति. इदानीं वयं गुरुलघुसंज्ञां पश्यामः. अन्यदेकं विचारः, अन्यः एकः विचारः अस्ति किमर्थं छन्दसः उपयोगः अस्ति इति. इदानीं वयं दृष्टवन्तः अक्षरसमत्वं किञ्चन अस्ति इति, परन्तु तद्विहाय केषाञ्चन श्लोकानां समानोच्चारणं शक्यं. साधारणभाषायां यदा पठामः शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तिः इति वयं पठामः. नाम तत्र कुत्रचित् आघातः दत्वा स्ट्रेस् कृत्वा, कुत्रचित् न्यूनाघातः कृत्वा साधारणभाषायां यथा पठामः तथा पठामः. परन्तु ईदृशानां श्लोकानां पठने तथा नास्ति. अत्र एकं क्रमं गृहीत्वा वयं पठितुं शक्नुमः. शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये इति अहं वदामि. अन्यदेकं समानछन्दसि श्लोकं गृहीत्वा तस्मिन्नेव विधानेन अहं वक्तुं शक्नोमि. उदाहरणाय धर्मक्षेत्रे कुरुक्षेत्रे समावेता समवेता युयुत्सवः कौरवाः पाण्डवाश्चैव किमकुर्वत सञ्जय, अथवा प्रातिपश्चन्द्रलेखैव वर्धिष्णुर्विश्ववन्दिता शाहसूनो शिवस्यैषा मुद्राभद्राय राजते. किञ्चन सम्बन्धः एव नास्ति, विषयः कश्चन अस्ति अत्र कश्चन अस्ति, परन्तु समानरीत्या उच्चारणं शक्यं. तत्र कालसमानता अस्ति वा पदेषु? कीदृशी समानता अस्ति इति इदानीं पश्यामः. तदर्थं गुरुलघुसंज्ञानां विचारः ज्ञातव्यः. इदानीं प्रत्येकस्य स्वरस्य सर्वे जानन्ति मात्रा भवति. ह्रस्वोकारस्य एकमात्रा, दीर्घ ऊकारस्य मात्राद्वयम् एवं भवति. इदानीं ह्रस्वोकारस्य उच्चारणे एकमात्रा आवश्यकी इति वयं वदामः, मात्राद्वयस्य उच्चारणे द्विमात्रा आवश्यकी इति वदामः. अतः प्रथमं लघु नाम किम् अथवा गुरु नाम किम्? सर्वसुलभं भवति गुरु नाम किम् इति. दीर्घो गुरुः, दीर्घस्वरः. उदाहरणाय रा गा छा इत्यादि. तदनन्तरं संयुक्ताक्षरपरो गुरुः, संयुक्ताक्षरपरो गुरुः नाम क्ष इति वस्तुतः केवलं क्ष इति वदति चेत् लघु स, परं किमर्थं तत् संयोग वर्तते खलु तत्र संयोगयुक्ताक्षरपरो गुरुः. ओ तत् परम्. अतः अक्ष इति लिखामि चेत् अगुरुः भवति, अगुरुः भवति, क्ष लघुः भवति. सर्वदा क्ष तस्य पुरतः निषेणस्वरः आगच्छति किल? न सर्वदा, षष्टि अक्ष्णोति, षष्टि षट् कक्ष किमपि वदामि तत् सर्वदा तस्मात् पूर्वं सर्वदा स्वरः आगच्छति, परन्तु यदा प्रथमम् आगच्छति तत्रापि नियमः अस्ति, तत्र नास्ति.
क्षा यदा आगच्छति यदा क्षत्रियः आगच्छति तत्र प्रथमः गुरुः इदानीं प्रश्नः अस्ति पश्यामः क्रमेण पश्यामः इदानीम् एतावत् आगतवन्तः वयं दीर्घो गुरुः संयुक्ताक्षरप्रभो गुरुः तदनन्तरम् अपरो नियमो वर्तते पादान्ते पादान्ते यः ह्रस्वः अस्ति तदपि विकल्पेन गुरुत्वं प्राप्नोति गुरुत्वसंज्ञां प्राप्नोति उदाहरणाय शुक्लाम्बरधरं विष्णु इति अभविष्यत् चेत् अस्माकं उच्चारणसमये शुक्लाम्बरधरं विष्णु यति भवति खलु तत्र किञ्चित् दीर्घायामः वयं तस्मात् अयं नियमः उद्भूतः नाम पद्यरचनासमये भवताम् अत्र स्वातन्त्र्यं वर्तते लघुअक्षरं स्थापयित्वा गुरुत्वात् गणनं शक्यं साधु एव पादान्तनियमः सः आम् एवं गुरुः संज्ञा ज्ञाता शेषो लघु यः गुरुः नास्ति शेषो लघु नाम यः यः स्वरः लघुः अस्ति तथा तस्याग्रे संयुक्ताक्षरो नास्ति किमपि स्वरात् अनन्तरं यद् विसर्गः विसर्गपरो अथवा संयुक्त अनुस्वारपरो परः गुरुः भवति गुरुसंज्ञां प्राप्नोति पर इत्युक्ते एषः परः भवति चेत् पूर्वं परं परं यदि तादक्षरं अपि च परः इत्युक्ते सैड् पूर्वमपि भवितुमर्हति परमपि भवितुमर्हति पर इत्यस्य अर्थः प्रायः बहुरिः तत्र संयुक्ताक्षरपरौ इत्यत्र बहुरिः अस्ति परन्तु अत्र मम वचनं प्रायः सम्यक् नासीत् इहि इति वदामि चेत् इकारस्य परः वस्तुतः विसर्गो अस्ति इति न वक्तुं शक्नुमः इति मम चिन्तनं प्रायः विसर्गसहितः यः अस्ति सः गुरुः इति वक्तुं शक्नोमि एवं लघुगुरुसंज्ञा ज्ञातः खलु इदानीम् अस्य लघु अभ्यासः अस्माभिः करणीयः भवान् कृपया आगत्य लघुगुरुसंज्ञां ज्ञापयतु अस्मभ्यं अहं सङ्केतं किम् उपयुज्यते इति न स्मरामि गुरोः कृते अयं संज्ञा वा अयं संज्ञा वा उपयुज्यते द्वितीयं वा द्वितीयं गुरुः वा लघोः कृते अस्तु साधु साधु आम् इदानीं यत्र यत्र तदपि कर्तुं शक्यते कश्चन तत्र आं ट्रेडिशन् अस्ति आं 01 एव सर्वत्र दृष्टवान् भवान् किं करोतु अपि अपि तथैव अस्ति यदि गुरुः अस्ति उदाहरणाय अत्र गुरुः अस्ति अतः भवता एवं स्थापनीयं तदनन्तरं श अत्र पश्यतु श लघु अस्ति वा गुरुः अस्ति वा श लघु अस्ति शशि अत्र एवं स्थापनीयं सर्वे प्रत्येकस्य स्वरस्य उपरि भवता तथा लिखितव्यं प्रथमपादं भवान् पूरयतु कृपया लघु भवति तथापि लघु भवति किल सत्यम् एतत् गुरु किल सम्यक् वीपि विष्णु सम्यक् अस्ति किल समीचीनं समीचीनम् इदानीं कृपया भवती अग्रिमपादं पूरयतु दृश्यते समीचीनं कृपया भवती अग्रिमं पादम् अङ्कयतु
दीर्घं नास्ति एतत् यु तथा डेश् आङ्ग्लके उपयुज्यते किन्तु तत् गुरु नास्ति भगिनि तत् प्र अस्ति खलु तत्र संयोग ओ प्रथमम् अस्ति यथा लघु लघु एव तस्मात् पूर्वम् अस्ति चेत् प्र यदि मध्ये अस्ति तर्हि तस्मात् पूर्वं वर्तते भवतः अनन्तरं गुरु अस्ति गुरु लघु अन्ते अस्ति इति गुरु भवति अन्ते एकनिमिषम् ए सर्वदा संस्कृते दीर्घः कन्नडभाषायां तर्हि अत्र गुरु रेफा अस्ति लघु पुनः अत्र गुरु घ अस्ति अग्रे किमस्ति ओ ओ अस्ति अस्तु गुरु लघु गुरु पुनः लघु गुरु तत्रापि विश्वासप्रश्नः ध्यायित् भवति चेत् तत्र न अत्र एतो सर्वदा दीर्घत्वं इत् भवति चेत् तकारकारणात् दीर्घत्वं प्राप्यते अतः यदि भवान् तत् दीर्घमपि न जानाति चेत् तदापि तत्र तकार नास्ति अपि चेत् दीर्घः भवति किल यथा अत्र अस्ति शान्तये तत्र शान्त इ अस्ति चेत् लघुत्वं शान्तये अस्ति गुरुत्वम् तत्र तु अत्ता नास्ति खलु तत्र तकारः नास्ति तत्र अत्र यदि लघु भवति लघुत्वम् अस्ति परन्तु सः उक्तवान् किल विकल्पेन गुरु भवति इति ओ आम् तेन आं तत्र अन्ते पठान्ते अस्ति अन्यः विकल्पः इदानीं चिन्तनीयः अस्तु इदानीं वयं लघुगुरुपरिचयं प्राप्तवन्तः पादान्तनियममपि दृष्टवन्तः इदानीं यति संज्ञां जानामः जानीमः यति यतिः यतिः नाम विरामः पादान्ते सर्वदा यतिः भवति उच्चारणसमये यत्र विरामः स्वीक्रियते तत्र यतिः वर्तते इति वयम् उक्तुं शक्नुमः इदानीं यतिः अत्र अस्ति अत्र अस्ति अत्र अस्ति अत्र अस्ति किञ्च अस्मिन् वृत्ते वृत्तः नाम छन्दस् इति छन्दसः अपरं नाम वृत्तः एतत् अयं श्लोकः अनुष्टुप् छन्दसि अस्ति इति एकदा वक्तुं शक्नोमि अथवा अनुष्टुप् वृत्ते अस्ति इति वक्तुं शक्नोमि कदाचित् वृत्तानां लम्बता यदा वर्धते यदा प्रत्येकस्मिन् पादे सप्तदश अक्षराणि भवन्ति अथवा एकविंशतिस्वराः भवन्ति तदा मध्ये विरामः आवश्यकः भवति पादस्य मध्ये तत्र मध्ये यः विरामः स्वीक्रियते तस्यापि यतिसंज्ञा वर्तते इति वक्तुं शक्नुमः इदानीम् अहं वदामि अष्टाक्षरानन्तरं यतिः वर्तते इति अत्र वक्तुं शक्नोमि इदानीं वयं पश्यामः यतिः नाम केवलं विरामः यत्र विरामः स्वीक्रियते स यतिसंज्ञकः उच्चारणसमये किन्तु यदि अत्र यतिसंज्ञकं किम् अस्ति इति वक्तुं शक्नुमः आम् अष्टमाक्षरः अष्ट इति संख्या अस्ति खलु सा संख्या यतिसंज्ञका यतिसंज्ञकी अस्मिन् वृत्ते किन्तु अत्र यदि मया अत्र विरामः न स्वीक्रियते चेत् अपि यतिसंज्ञा भवति वा यथा विष्णुसहस्रनामं वदामः तत्रापि तदपि अनुष्टुप् छन्दसि अस्ति तत्र कदाचित् मध्ये पदयोः तत्र मध्ये विरामः न स्वीक्रियते बहुधा स्वीक्रियते क्रियते तदपि कर्तुं शक्नुमः किन्तु तत्र यथा
स्वीकर्तुम् अर्हता अस्ति इत्येव वदति शास्त्रम्. ओ अर्हता अस्ति, अर्हता अस्ति. अस्तु अस्तु. नाम पद्यरचनासमये नियमाः भवन्ति, यतिः अत्र भवितव्यम्, अत्र भवितव्यम्, एते एतानि अक्षराणि समाप्य यतिः स्वीकरणीया एव इति नियमाः भवन्ति. तदनुसारं पद्यरचनं करोति कविः. किमर्थम्? उच्चारणसमये सौलभ्यार्थं, माधुर्यार्थं तथा क्रियते. तद् तस्य उपयोगः वयं कुर्मः वा न वा इति भिन्नः प्रश्नः. ओ अस्तु. तर्हि यदा विश्वं विष्णुर्व षट्कारो तथा तत्र षट्कारः न वदन्ति जनाः. तद् यद्यपि तत्र यदि विरामः स्वीक्रियते चेत् चकारः भवितव्यं खलु? तथा साधारणभाषायां तथा. अत्र किञ्च बहुधा एवं भवितुम् अर्हति यत्र विसर्गसन्धिः अत्र भवितुम् अर्हति, तदनन्तरम् अन्यस्य प्रारम्भः भवितुम् अर्हति. साधारणभाषायां तत्र विरामः न स्वीक्रियते, परन्तु तत्र उच्चारणभेदः वर्तते. तत्र यतिः यत्र अस्ति तत्र तदपि चलति एव. परन्तु किं न अनुमतं नाम गुणसन्धिः तादृशं न कर्तुं शक्यते यत्र यतिः अस्ति. अतः पद्यरचनासमये तस्य अवधानं दातव्यम्. उदाहरणाय अत्र गणे गणे श इति न भवितुमर्हति, शब्दस्य खेदः न भवितुमर्हति. परन्तु समासस्य पादान्ते पादान्तस्य विषये अस्तु, यतिः यत्र अस्ति तत्र एकमेव समस्तपदम् अनुवर्तितुं शक्यते, तत्तु अस्ति एव. एकमेव समस्तपदम् अनुवर्तितुं शक्यते. उदाहरणाय अर्धचन्द्र इति भवितुमर्हति. अत्र अर्धचन्द्र इति अनुवर्तितुं शक्नुमः. उदाहरणम् अन्यत् उदाहरणं पश्यामः. यत् श्लोकम् उक्तवान् अहं, प्रातिपश्चन्द्र लेखैव वर्धिष्णुर् विश्ववन्दिता शाहसूनो शिवस्यैषा मुद्राभद्राय राजति. एतदपि अनुष्टुप् छन्दसि एव अस्ति. अत्र किं समानमस्ति इति पश्यामः वयम्. अत्र अस्यापि उच्चारणं समानरीत्या शक्यमिति प्रदर्शितमेव पूर्वं. किं मुख्यम्? अत्र पश्यामः, अत्र पञ्चमो अक्षरः, पञ्चमो लघुः सर्वत्र, सर्वेषु पादेषु पञ्चमाक्षरं लघु. पश्यामः, शुक्लाम्बरध लघु, पश्चात् शशिवर्णं च लघु, प्रसन्नवद द लघु, सर्वविघ्नोप लघु, तदनन्तरं प्रातिपश्चन्द्रले चन्द्र लघु, वर्धिष्णुर्विश्व लघु, शाहसूनोषि लघु, मुद्राभद्राय लघु, सर्वत्र पञ्चमाक्षरं लघु भवति. तदनन्तरं षष्ठः द्विचतुर्थयोः भवति सप्तमम् अस्तु. तदनन्तरं गुरुः षष्टमाक्षरः सर्वत्र गुरुः भवति. ददादा सर्वत्र गुरुः अस्ति एव. तद्विहाय प्रथमतृतीयपादयोः सप्तमाक्षरमपि गुरुः भवति. परन्तु द्वितीयचतुर्थपादयोः
सप्तमाक्षरं किं भवति लघु लघु भवति वा पश्यामः तत्र लघु अस्ति लघु अस्ति तत्र लघु अस्ति चतुर्थैव शान्त अत्र लघु अस्ति तर्हि इक्षताम् अत्र प्रथमे अत्रैव नियमः वर्तते पञ्चमाक्षरात् अनन्तरं बहु आवश्यकः नियमः ददादा इति भवति तदनन्तरम् अत्र ददाद इति भवति ददाद इति भवति एवम् इदानीं किं भवति अत्र अन्यः नियमः अपि वर्तते अन्यः नियमः कः नाम द्वितीयतृतीययोः एकः गुरुणा भवितव्यम् एकेन गुरुणा भवितव्यम् अत्र शुक्लाम्ब इति अस्ति एकः गुरुः अस्ति गुरुः अस्ति एकः अत्रापि एकः गुरुः अस्ति एवमस्ति चेत् एकमेव गुरुः भवितव्यं वा न्यूनातिन्यूनम् एकम् तस्मादपि अधिकं भवितुमर्हति अनेन वृत्तं पथ्यानुष्टुब् संज्ञां प्राप्नोति पथ्यानुष्टुब् नाम अस्य छन्दसः नाम अनुष्टुब् नाम छन्दसां जातिः वस्तुतः सर्वे जानन्ति खलु सर्वत्र अष्टाक्षराणि यत्र सन्ति अष्टस्वराणि पादे यत्र सन्ति पादचतुष्टयमस्ति तर्हि अनुष्टुब् छन्दस् इति वक्तुं शक्नुमः अन्यत् किमपि न आवश्यकं तस्मादेव किञ्चित् सौन्दर्यं तत्र प्रतिभाति तदनन्तरम् इतोपि वैशिष्ट्ययुक्त उच्चारणं पथ्यानुष्टुभा कल्पते कल्पितम् अतः अन्याः इदानीम् उक्ताः नियमाः अनुसरणीयाः अत्र पश्यतु भवतां बहु स्वातन्त्र्यमस्ति नाम इदं गुरुः भवेत् लघुः भवेत् किमपि भवितुमर्हति अत्रापि केवलम् एतदुक्तं एतयोः एकः गुरुः भवितव्यः अन्यत् किमपि भवितुमर्हति तत्रापि स्वातन्त्र्यमस्ति चतुर्थे तु स्वातन्त्र्यमस्ति एव तदनन्तरं पादान्तनियमतः अत्रापि किञ्चित् स्वातन्त्र्यं वर्तते अतः बहु साधारणछन्दस् नाम अनुष्टुप् छन्दस् एवं वदन्ति यत् सत्यमपि यत् अनुष्टुभिः पद्यरचनं बहु सुलभम् इति सर्वः अपि कर्तुं शक्नोति केवलं नियमानां स्मरणम् आवश्यकं वयम् अभ्यासमपि कुर्मः बहु सुलभमेव अस्ति अतः एव बहु लोकप्रियम् इति ऋषिप्रियम् इति वक्तुं शक्नुमः तेषां कृते सुलभः अस्ति इति ते बहुधा अनुष्टुप्छन्दसि एव पद्यं रचितवन्तः तेषां कृते सर्वं सुलभमेव अस्माकं कृते सुलभम् अस्ति अतः ते अनुष्टुप्छन्दसि प्रायः रचितवन्तः कदाचित् समाक्षरत्वस्य अभावो भवति आम् इदानीं छन्दसा भेदः कश्चन अस्ति इङ्ग्लिष् भाषायाम् आङ्ग्लभाषायां यदि भवान् किमपि पद्यं लिखति तत्र लघुगुरुमात्रया न भवति यत् तत्र पद्यपठनं तथा एव भवति यथा सामान्यभाषायां वचनं भवति केवलं स्ट्रेस् यत्र तत्र किञ्चित् साम्यं भवति यत् कुत्र आघातः कल्प्यते दीयते तस्मात् सौन्दर्यं भवति किञ्चित् समानता भवति भिन्नपादेषु तथैव यद्यपि अत्र मात्रानियमेभ्यः किञ्चित् समानता सूचिता भिन्नभिन्नपादेषु उच्चारणे समानता भवति तथैव वेदमन्त्रेषु मात्रां तावद् न पश्यन्ति इति मम चिन्तनं ते तत्र उदात्तानुदात्तस्वरितादि स्वराणां किञ्चित् साम्यं पश्येयुः तदपि सम्यक् न दृष्टवान् परन्तु
एवं मम कल्पना अस्ति, सम्यक् न जानामि। इदानीं विषयः अस्ति तादृशेषु वेद वैदिक मन्त्रेषु छन्दसाम् अभिज्ञानं कदाचित् रुचिकरं कदाचित् बहु आवश्यकम् अपि सम्यक् उच्चारणाय। अतः एव सर्वदा मन्त्रस्य उच्चारणस्य उच्चारणात् पूर्वं छन्दः कः इति स्मरणं कुर्मः, खलु? उदाहरणाय गायत्री छन्दसि, गायत्रीमन्त्रस्य जपः भवति, सर्वदा उच्चारणात् पूर्वं ऋषिक छन्दस् छन्दो छन्दः कः इति स्मरामः एव। परन्तु अत्र पश्यतु, तत् सवि दुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। अत्र किं पश्यामः वयं, पादत्रयं वर्तते, प्रथमपादे कति स्वराः सन्ति? एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त, सप्त सप्त। द्वितीयपादे एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट। अन्तिमे पादे एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट, अष्ट तत्र किं कुर्वन्ति, यदा यद्यपि सर्वदा स्वरस्य उपरि अवधानम् आवश्यकं, तथापि यतेः उपरि अवधानम् आवश्यकं, कदाचित् छन्दसः अनुसारं यदि उच्चारणं कर्तुम् इच्छामः तदा शास्त्रीयजनाः किं कुर्वन्ति, अत्र समीकुर्वन्ति, वरेणीयम् इति वदन्ति, वरेण्यं। तस्मात् अत्र अष्टस्वराः भवन्ति सर्वत्र, तस्मात् अपि सौन्दर्यः अस्माभिः अनुभूयते एव। वरेण्यम् इति कृत्वा वदन्ति, तस्मात् सर्वत्र अत्रापि अष्टस्वराः अर्थः भवति, अर्थः प्रायः तत्र वरेण्यम् इत्येव भवितव्यं, तस्मात् एव अर्थः भवति, परन्तु उच्चारणसमये वरेणीयम् इति कुर्वन्ति। अन्यत्र क्वचित् त्र्यम्बकं यजामहे इति तत्रापि विभज्य कुर्वन्ति, तत्र अर्थः भवति, त्र्यम्बकम् इति वदामश्चेदपि अर्थः भवति इति वक्तुं शक्नुमः, परन्तु अत्र तथा न भवति इति मन्ये। परन्तु तत्र ओं तत्र ओङ्कारस्य एकः ओङ्कारस्य योजनम् एकमात्रः इति चिन्तयामि। इदानीं भवान् ओं तत्सवितुरोरेण्यम् इति भवान् वदेत्, अन्य कश्चित् ओं भूर्भुवस्वः तत्सवितुरोरेण्यम् इति वदेत्, ततः एतत् ज्ञायते ओङ्कारो वा ओं भूर्भुवस्वरो वा इति अस्मिन् श्लोकान्तर्गतौ नास्ति, तद् शुभं सूचितुं वा अनुभोक्तुं विशिष्य संयुज्य तदनन्तरम् एतद् उच्यते। तत्र ओं शुक्लाम्बरधनमपि भवति, अतः तत्र नव अथ एव। आम्, इदानीम् अस्माभिर्दृष्टं यत् समाक्षरत्वात् समस्वरत्वात् कश्चन सौन्दर्यो वर्तते, तद् अस्माकम् आलङ्कारिकैः स्वीकृतमपि, तद्विहाय सममात्रात्वादपि सौन्दर्यं भवितुमर्हति। मूढजहीः धनागमतृष्णां कुरु सद्बुद्धिं तद्वशम्। मूढजहीः धनागमतृष्णां कुरु सद्बुद्धिं मनसि
वित्रिष्णाम यल्लभसे निज कर्मो पातम वित्तम तेन नोदय चित्तम। इदानीं कृपया भवान् आनन्दः कुर्यात् गणनां प्रत्येकस्मिन् पादे मात्राणाम्। एषः किल न संज्ञा चिह्नं परिवर्तितम्। ओ आं सम्यक् भवान् किं करोतु, लेखनं नावश्यकं, भवता गणना आवश्यकी। अस्मिन् चषके केनापि न स्पृष्टं तत्र कति कति अतः अत्र अस्तु पश्यामः। द्वे त्रीणि चत्वारि पञ्च षट् सप्त सप्त मात्रा अभवत्, कथम् अभवन् अत्र मूढ एकनिमिषं पश्यतु, एकं द्वे मूढ मात्राद्वयं, ओ मात्रा तथा ओ मात्रा अत्र अक्षरगणः अक्षरगणः नास्ति। अस्तु अतः एव अहं दृष्टवान् मूढ ओ अस्तु अस्तु लिखामि। तर्हि अक्षरगणना कृत्वा यदि दीर्घत्वमपि तत्र स्थापयति चेत् तर्हि एकं द्वे त्रीणि चत्वारि पञ्च दीर्घत्वं द्वयं तर्हि सप्त गुरु अस्ति चेत् मात्राद्वयं, रघु अस्ति चेत् मात्रा एकम्, अत्र एकं द्वे त्रीणि किल त्रि पश्यतु अहम् एकं गणनां करोमि, प्रथमपादस्य अहं गणनां एकं द्वे त्रीणि चत्वारि चत्वारि पञ्च षट् सप्त अष्ट नव नवदश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश षोडश मात्रा। अत्र किमर्थं केवलं लघुगुरु लघुगुरु तत् स्थापयित्वा एव अग्रे गुरु इत्यस्य मात्रा द्वितीय एतत् बहु मुख्यं किमर्थमिति वदामि, अतः भवान् भवतः रीत्या अत्र ट्रिकी अस्ति वा, अस्तु अहं कथं चिन्तयन् आसम् तत्र लघु लघु गुरु सद् दीर्घं सद् अतः दीर्घमस्ति आम् बुध् आम् अत्र पुनः बुद्धिं दीर्घं लघु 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 दीर्घं दीर्घं। तर्हि मम चिन्तनमासीत् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश कति अत्र गुरवः कति पूर्वम् एकादश खलु तत्र एकं द्वे त्रीणि चत्वारि पञ्च षट् लघु लघु अस्तु चत्वारि पञ्च अस्तु षोडश अत्युत्तमम् अत्युत्तमम्। एवम् एतादृशं गणितं वृत्तरत्नाकरनामग्रन्थे दृष्टं, नाम तत्रापि एवमेव गणितस्य किञ्चन उपयोगो वर्तते। तद्विहाय पिङ्गलस्य पिङ्गलः नाम छन्दोशास्त्रस्य प्रायः पिता इति वक्तुं शक्नुमः, तस्य महान् किञ्चन प्रामुख्यं वर्तते गणितस्य विषये, अस्माकं सम्प्रदायस्य सम्बन्धस्य विषये च।
सः किं कृतवान् बैनरी सिस्टम् इति वदामः तदेव अस्ति वस्तुतः इदानीं कति अनुष्टुप् छन्दांसि भवितुम् अर्हन्ति इति मम प्रश्नः सङ्गणकाभियान्त्रिकाः ये न सन्ति ते प्रथमं प्रयत्नं कुर्वन्तु भवती सङ्गणकाभियान्त्रिका नास्ति खलु अस्ति अस्तु तर्हि भवती किं वक्तुं शक्नोति यत् कति अनुष्टुप् छन्दांसि भवितुम् अर्हन्ति इति नाम अष्टाक्षरवृत्ताः तदेव तत् केवलं तत्र पञ्चमः दीर्घः भवतु इति पथ्यानुष्टुप् अनुष्टुप् जातौ अस्तु पथ्य इति केवलम् अष्ट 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 तादृश तावदेव इदानीं लघुगुरुविन्यासः कति भवितुम् अर्हन्ति अष्टाक्षरे लघुगुरुविन्यासः कति भवितुम् अर्हति अर्हन्ति एकस्मिन् पादे टु रेस् टु टु फीट् नाम टु टैम्स् टु एट्सेट्रा इति कृत्वा टु रेस् टु एय्ट् इति भवति 256 इति कृतम् एवं पिङ्गलेन गणितं कृतम् अतः तस्य किञ्चन गणिताभिमानिषु अभिमानो भवति एव तस्मिन् एवं सममात्रत्वात् अत्र सौन्दर्यं वर्तते अस्मिन् वृत्ते तत्र इदानीमपि उत्तरं किमर्थं कति अनुष्टुप् छन्दसि कति श्लोकाः भवितुम् अर्हन्ति खलु तत्र तत्र 32 भवति खलु तत्र लघुगुरु आल् काम्बिनेशन् भवति तत्र खलु यदि परन्तु अहं पृष्टवान् किञ्च किमपि श्लोकं करोति चेत् केवलं पादानां मिश्रणमेव भवति अतः एकस्य गणनं करोति चेत् पर्याप्तम् इदानीम् अतः सममात्रत्वात् सौन्दर्यं वयं दृष्टवन्तः अग्रे अनुष्टुप् धातौ अन्येपि छन्दांसि भवितुम् अर्हन्ति एव वाल्मीकिरामायणे भवन्तः कदाचित् पश्येयुः किञ्चन श्लोकः वर्तते तत्र अत्र गुरु न स्तः एव लघु स्यात् कथं तथापि उच्चारणं शक्यं तत्र विशेषाः भवन्ति भविपुला नविपुला इति इत्यादि विशेषाः भवन्ति ते अपि अनुष्टुप् जातौ एव अन्तर्भूताः अष्टाक्षराः यत्र सन्ति तत्र अनुष्टुप् छन्दः ज्ञेयः एवम् अन्यछन्दांसि अपि सन्ति विशेषाः तेषामपि वाल्मीकिना उपयोगः कृतः एव तत्र यदा विरामं स्वीकुर्मः तदा सन्धिः न भवति तत्र उच्चारणम् इत्युक्ते रामो इति रामः इति वदामः चेत् तत्र गणनायां भेदः कदापि भवति वा न भवति किञ्च सन्धिः प्रथमं सन्धिः कदाचित् भवितुम् अर्हति पादान्ते यत्र यतिः स्वीक्रियते तत्र सन्धिः भवितुम् अर्हति एव परन्तु तेन उच्चारणभेदः नाम सन्धेः विभज्य वचनं भवितुम् अर्हति इति मम चिन्तनं केचन तथैव वदन्ति अन्ते ओ इति उपयुज्य एव अग्रे गच्छन्ति तत्रापि किमपि परन्तु यदा रचनां कुर्वन्ति तदा तत्र सन्धिविभजनं भवति चेत् कथं भवति इति चिन्तयित्वा रचना भवति वा एवमेव भवति तत्र किं सन्धिविभजनं भवति अपि चेत् तद् गुरु एव भवति किल न जानीमः अन्ते पदान्ते भवति किल तत्र न ज्ञातुं शक्नुमः श्लोकस्य यदि विभजनं भवति चेत् द्वितीयपादे प्रथम अक्षरस्य भेदः भवितुं शक्नोति इति आम् आम् सत्यम् न न मम प्रश्नः अस्ति यदा रचना कविः यदा श्लोकस्य वा किमपि रचनां करोति तदा एव एतत् सर्वं चिन्तयति वा नो चेत् तस्य चिन्तनीयं सः किं चिन्तयति अत्र गुणसन्धिः न भवितुमर्हति उदाहरणाय अत्र यावच्छक्यं केनचिदपि सन्धिना न भवितव्यं समस्तपदेन न भवितव्यं परन्तु तथापि कदाचित् अनिवार्यपरिस्थितिः भवेत् यत्र
किमपि काचित् विवक्षा अस्ति तदर्थम् अस्मिन् वृत्ते तद् आवश्यकं स्यात् तत्र समस्तपदस्यापि विभजनं भवितुमर्हति परन्तु सः श्रेष्ठः पद्य श्रेष्ठपद्यम् इति न उच्यते तत्र तथा श्लोकस्य मध्ये सर्वदा सन्धिः नित्या इति किं काचित् उक्तिरस्ति परन्तु तस्यापि बहुधा उल्लङ्घनं भवति एव नाम अत्र चिन्तयन्तु यण्सन्धिः कुत्रचित् भवितुमर्हति साधारणतः अहं वदामि यत्र यदा वयं रचनां कुर्मः तदा यण्सन्धिः कार्या एव परन्तु तथापि केचन न कुर्वन्ति अनिवार्यता न वर्तते एव तत्र सन्धिकरणं सन्धिकरणीयम् इति वदन्ति परन्तु तस्य प्रमादः क्रियते कदाचित् एवं लिखन्ति ध्वनि आयाति अथवा सम्यक् नास्ति परन्तु अस्तु एवं लिखन्ति यण् सन्धिः न कुर्वन्ति यण् सन्धिं न कुर्वन्ति तत्रापि धीः अस्ति धीः फलानि आयान्ति तत्र उक्तं तत्र विसर्गः नास्ति अस्तु अन्यद् उदाहरणं चिन्तितव्यं परन्तु कदाचित् सन्धिः भवितुम् अर्हति ते न कुर्वन्ति मित्राणि आगच्छन्ति मित्राणि आगच्छन्ति मित्राणि सन्धि करणीया इति एकः भेदः अस्ति किल गद्यप्रत्ययोः सन्धिः कुत्र कुत्र करणीया इति यदा प्रश्नः उदेति तदा साधारणतः किं वदन्ति एका कारिका वर्तते तदनुसारं श्लोके सर्वदा सन्धिः कार्या इति उक्तं तथा अन्यत्र विवक्षानुसारम् इति वदन्ति विवक्षानुसारं नाम यत्र अस्माभिः साधारण उच्चारणे यदा विरामः स्वीक्रियते तदा सन्धिर्नावश्यकी परन्तु यदि सन्धिर्नावश्यकी इति वदामि तत्र सन्धिः कृता मया किमर्थं तत्र सन्धिः पुल्लिङ्गशब्दः किमर्थं पुनः पुनः कृतः सन्धिः कृतः सन्धिः प्रथमं चिन्तितवान् एवमेव भवति भवति यदा अस्माकमपि तथैव संस्कारः जायते मध्ये ज्ञातोऽस्मि सन्धिर्क्रियते इति यदि अहं तत्र यतिं न स्वीकर्तुम् इच्छामि वचनसमये तर्हि तत्रापि सन्धिकार्यसन्धिकार्य इति ते वदन्ति गद्ये अपि अनिवार्यं तत्र यत्र यतिः न स्वीक्रियते गद्ये अपि अनिवार्यं न इदानीम् अहं वचनं यदा अहं वदामि गद्यमेव खलु तथा एतदपि स्मर्तव्यं कश्चन पद्यं रचयति तत् क्षणमेव तद् काव्यमिति न वक्तव्यं तत्र रसः अस्ति चेत् तदा एव काव्यं भवति नो चेत् केवलं पद्यरचनं तत्रापि भवति किल तत्र धातुः अस्ति कवते यदा कोऽपि वर्तते चेत् सः कवते इति न वक्तव्यं तत्र भवति चेत् तत् अर्हता भवति चेदेव वक्तव्यं सः कवते इति काव्यं नाम कवितुं योग्यम् इति स्यात् भिन्नभिन्नछन्दांसि भिन्नभिन्नभावं प्रकटयितुं शक्नुवन्ति उदाहरणाय कानिचन उदाहरणानि वदामि जटाटवीगलज्जलप्रवाहपावितस्थले गलेवलम्ब्यलम्बिताम्भुरङ्गतुङ्गमालिकाम् इति वदामि
ढमट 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 ढमन निनाद वट ढमर वयम चकार चंड तांडवम तनोतुन शिव शिवम ददा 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 इति भवति। तस्मात् किंचन भावः वर्णितः अद्भुतम् अस्मभ्यं प्रापयति केवलं साध्वनिः एव ददा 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 किमपि नृत्यमपि स्मारयेत् खलु। एवं भिन्नभिन्नछन्दसां भिन्नभिन्नभावस्य प्रकटने औचित्यम् अधिकं भवति। नियमाः न सन्ति तथापि कन्वेन्शन् इत्यपि नास्ति। पद्यरचनासमये यदि कस्मिन्नपि विषये सन्तोषः अस्ति वा दुःखः अस्ति तदनुसारं स्वाभाविकतया तदनुसृतं छन्दसं स्वीकुर्वन्ति। नो चेत् कदाचित् सम्यक् न भवति। ये महाकवयः सन्ति नाम अस्मिन् काले अपि ये साधारणकवयः महाकविः इति वदामः ते अपि वदन्ति एव यदि ते सर्वाणि काव्यानि अधीय एतस्य छन्दसः औचित्यम् अस्य भावस्य कृते बहु सम्यक् भवति इति ते वदन्ति तावदेव। न वक्तुं शक्यते केवलं काव्यं दृष्ट्वा एव वक्तुं शक्यते। प्रायः कस्यचित् तादृशं दृष्टं स्यात् परन्तु मया न श्रुतं एतावत्। उदाहरणाय यदि उदाहरणं पश्यामः अहं सूचयिष्यामि। इदानीं केषाञ्चन अक्षरछन्दसाम् अक्षरछन्दः नाम यदा पथ्यानुष्टुप् दृष्टवन्तः समाक्षरत्वं यत्र भवति अक्षरछन्दः इति उच्यते सममात्रात्वात् मात्राछन्दो इति छन्दः इति ज्ञेया छन्दस् श्रीलिङ्गे एवम्। इदानीम् अक्षरछन्दसां किञ्चन पश्यामः। तस्मात् पूर्वं किमपि वक्तुम् अहं विस्मृतवान् गणानां विषये। सर्वे वदन्ति गणाः भवन्तौ इति उक्तवन्तः तावत् प्रामुख्यं नास्ति। इदानीम् अहं किं कानिचन अक्षराणि लिखामि तेषाम् अर्थः नास्ति अतः चिन्तितुं न प्रयत्नं कुर्वन्तु। यमाता राज भान सलगम् इदानीम् एकं यमाताराजभानसलगम् अक्षरत्रयं स्वीकरोतु अमुकम् अक्षरम् अमुकम् अक्षरं तमुकम् अक्षरं तस्य कति भेदाः अक्षरत्रयस्य भिन्नभिन्न लघुगुरुसंज्ञाः भवितुम् अर्हन्ति तादृशाः कति भवितुम् अर्हन्ति। उदाहरणाय सर्वलघुः भवितुम् अर्हति सर्वगुरुः भवितुम् अर्हति अथवा प्रथमः लघुः भवितुम् अर्हति एवं भवितुम् अर्हति न वा सत्यं तस्मात् कति भवितुम् अर्हति अष्ट 2:3 अतः तेषां काचित् तेभ्यः किञ्चन नाम दत्तं किमर्थं दत्तं छन्दसां लक्षणवचनार्थम्। इदानीं यगणः नाम यत्र एवं भवति प्रथमः ह्रस्वः तदनन्तरं दीर्घः तदनन्तरं दीर्घः
तथैव मगणः मातारा अतः एतत् सर्वं स्मर्तुं गणानां नामानि स्मर्तुम् एतद् प्रसिद्धं नेमोनिक् इति आङ्ग्लभाषायां वदन्ति शब्दः अस्ति निमाताराजभानसलगं निरर्थकं शब्दं तस्य केवलम् एतत् प्रयोजनं गणानां नामानि अस्मभ्यं स्मारयति यगणः मगणः तगणः रगणः जगणः भगणः नगणः सगणः तावदेव ल अग्रे ओ किमर्थं त्रयं स्वीकृत्य तत् कुत्रापि दृश्यामः किमर्थं न चतुष्टयं पञ्च आर्बिट्ररि वस्तुतः आर्बिट्ररि प्रायः माधुर्यकारणात् त्रयं माधुर्यं किमपि नास्ति किञ्च अनेन किमपि न भवति अक्षरत्रयस्य गुणितमेव न भवति तत् तदनुसारं यतिः न भवति किमपि न भवति केवलं मम चिन्तनमस्ति किमर्थम् अक्षरत्रयस्य ग्रहणं कृतम् अक्षर एकस्य ग्रहणेन अपि वक्तुं शक्यते इति वक्तुं शक्यते किमर्थं न गुरु गुरु इति वदन्ति तत् स्थाने संक्षेपार्थम् गणस्य दीर्घत्वम् अपेक्षितं परन्तु तदनन्तरं भिन्नगणानां स्मरणम् अपेक्षितं खलु यदि लम्बैः अक्षरैः गणस्य गणसंज्ञां दद्मश्चेत् तर्हि गणानां सङ्ख्या अधिका भवति तेन अस्माकं कवेः क्लेशः भवति अतः किमपि द्वयोः मध्ये त्रीणि स्वीकृतं केवलं लक्षणविवरणाय एव यथा अत्र अस्ति अक्षरछन्दसां विषये गणः अस्ति तथैव मात्रछन्दसः विषये अपि गणः अस्ति तत्र अक्षरचतुष्टयं स्वीक्रियते अक्षरचतुष्टयम् अस्तु तत्र किं भवितुमर्हति मात्रचतुष्टयं अयमेकः गणः गुरुगुरु तदनन्तरम् अयमेको गणः अयमपरः गणः तदनन्तरम् अयमन्यः गणः अयम् अपरः गणः एवं षड् भवितुम् अर्हन्ति पञ्च एव वा अस्तु एवं गणाः सन्ति किञ्चन उपयोगः नास्ति केवलं लक्षणानां स्मरणार्थं तदपि एकविधानं न मह्यं प्रियं न अनेकेभ्यः प्रियमपि एतद् यमाताराजभानसलगं वा एतद् वा तद्विहाय अपि बहु सुलभतया स्मर्तुं शक्यते ददा इत्येव पर्याप्तं किमर्थं तत्र ये कवयः ये पद्यरचकाः सन्ति तेषु मया उक्तं विधानं छन्दसः स्मरणार्थं बहु लोकप्रियमस्ति किञ्च तत्र यते अपि अवधानं दातुं शक्यते तथा स्मरन्ति जनाः तदर्थम् एतस्य ज्ञानं न अपेक्षितं केवलं वृत्तस्य पुस्तकस्य पठनेन छन्दसः लक्षणं कथं भवितव्यं शास्त्रानुसारम् इति अवगन्तुम् अस्य ज्ञानम् आवश्यकम् एव एतयोः नामानि न सन्ति एव केवलम् अस्ति एतयोः नामानि न सन्ति एतयोः नामानि सन्ति अस्तु एतेषां कार्यमेव कदापि प्लुत न भवति प्लूतस्य ऋ इति भवति खलु कर्तॄणां सोऽपि गुरुः इति एव गणीयते आम्
इदानीम् अहं दर्शयामि भिन्न छन्दा छन्दसां सूचिः किञ्चन काचन तत्र अनुष्टुप् भवान् उक्तवान् किल पद्य पद्यानुष्टुप् तत्र पथ्यानुष्टुप् पथ्यानुष्टुप् छन्दसि कथं त्रयाक्षरान् स्वीकृत्य कथं गणितुं शक्नोति तत्र अष्ट सन्ति हा अन्यत्र स्वातन्त्र्यमस्ति भवतः केवलं तत्रैव अन्तिमम् एवम् अस्तु यत्किमपि भवान् यदृच्छया भवान् कर्तुं बहु वेगेन गच्छामि भिन्नछन्दसाम् एकं पठनं कारयामि पर्यटनं प्रथमस्तम्भे समूहः अस्ति समूहः नाम अक्षरछन्दस्व मात्रछन्दस्व दीर्घं करोति वा किञ्चित् तत्र तदनन्तरम् अत्र संज्ञा भवति अक्षरछन्दस्सु भिन्नभिन्न उपगणाः सन्ति उदाहरणाय अनुष्टुप् त्रिष्टुप् इत्यादि पश्यामः वयं यत् प्रथमम् अक्षर एकाक्षरस्यापि किञ्चन उक्तं शास्त्रेण स्त्री इति छन्दस् एकमेव अक्षरं दा गुरुः अस्ति चेत् गुः स्त्रीः इति सूत्रं लक्षणं तदनन्तरं ओ स्त्री वा अस्तु स्त्री इति दृश्यते मम दोषः स्यात् परीक्षणीयम् उपयोगः नास्ति कोऽपि एकाक्षरी तावत् न लिखति अनन्तरं गौ स्त्री इति अस्ति मो नारी अस्ति तद् भवितुमर्हति गौ नाम गुरुद्वयं दादा सत्येव नारी इत्युच्यते तादृशम् अहं दृष्टवान् सूत्रं नाम किं कुत्र अस्ति सूत्रं छन्दशास्त्रं छन्दशास्त्रे के वृ इति लिखितं मया केदारस्य केदारभट्टस्य वृत्तरत्नाकरे स्यात् अथवा पिङ्गलस्य किमपि मुख्यं शास्त्रम् अस्ति यथा व्याकरणे अष्टाध्यायी अस्ति तत्रापि किमपि अस्ति वा तत्र तस्य अहम् अन्ते सूचयिष्यामि चिन्ता नास्ति ईमेल् प्रेषयतु वृत्तरत्नाकरं नाम बहु प्रसिद्धं वृत्तमञ्जरी इत्यपि अस्ति पिङ्गलस्य शास्त्रं सर्वस्य मूलं मो नारी रो मृगि एतत् एतेषां सर्वेषाम् अक्षरचतुष्टयमेव अक्षरत्रयं मगनः मो नारी नाम मगनः यत्र अस्ति प्रत्येकस्मिन् पादे सः नारी इत्युच्यते तर्हि गुः स्त्री इति अस्ति किल एकः गुरुः एकः गुरुः एकाक्षरमेव भवति तत्र एकाक्षरमेव भवति गौ स्त्री गौ स्त्री प्रथमं स्त्री इति लिखितं मया द्वितीयस्य नाम स्त्री इति तत्र गौ नाम अक्षरद्वयं परन्तु तत्र किमर्थं गुरुद्वयं तत्र स्त्री एकम् एव किल अहं कृतवान् स्त्री एव पदम् अस्तु अस्तु एते सर्वे मुख्यानि न सन्ति कुत्रापि न दृश्यते तेन मात्रा किल तत्र अक्षराणां विवरणं नास्ति किल भवान् अक्षराणां विवरणमेव अक्षरछन्दांसि एते एकस्मिन् पादे यदि एकः एव गुरुः अस्ति तर्हि प्रथमसंज्ञाम् अर्हति अक्षरद्वयम् अस्ति प्रत्येकस्मिन् पादे द्वितीयसंज्ञाम् अर्हति अक्षरद्वयं वा गुरुद्वयम् अक्षरद्वयं द्वयं यः गुरुः अस्ति गुरुः अपि अस्ति तर्हि तद् इति उच्यते पञ्चाक्षरी षडाक्षरी तत्सर्वं विद्युल्लेखा किञ्चित् मह्यं रोचते विद्युल्लेखा प्रत्येकस्मिन् पादे विद्युल्लेखा इति गायत्रीछन्दसः विशेषः
गायत्री छन्दसि साधारणतम साधारणतः गायत्री छन्दस कृते किम् आवश्यकम् प्रत्येक पादत्रयस्य आवश्यकता अस्ति यस्य त्रिपादी गायत्री इति भवन्तः चिन्तितुं शक्नुवन्ति साधारणतः षड् अक्षरा भवन्ति यद्यपि अष्टाक्षरी गायत्री अपि भवितुम् अर्हति साधारणतः षड् अक्षराः भवन्ति इति चिन्तितुं शक्नुवन्ति षड् अक्षराणि भवन्ति इति तत्र दादा स एतत् सुलभमस्ति एवं दादा इति अस्ति चेत् प्रत्येकस्मिन् पादे तर्हि तनुमध्यमा इत्युच्यते तदनन्तरं यगण तगण यगण द्विधा वक्तुं शक्नुमः खलु लक्षणं दादा दददादा इति वक्तुं शक्नुमः तद्विहाय तय इति वक्तुं शक्नुमः तत्र गायत्री गणः वा गायत्री तनुमध्य तनुमध्यमा एकस्य छन्दसः विशेषः तस्यां जातौ अग्रे पश्यामः अनुष्टुभिः भवन्तः इदानीं पथ्यं दृष्टवन्तः पथ्यावक्त्रम् इति तदेव भवन्तः दृष्टवन्तः सर्वप्रसिद्धम् एतत् छन्दः शुक्लाम्बरधरं तदेव अत्र पश्यतु अस्ति ओ वक्त्रवत् एवं भेदाः भवन्ति अनुष्टुभिः पथ्यानुष्टुभ् पथ्यवक्त्रम् अथवा बहु प्रसिद्धं यद् भवतां परिचयो वर्तते इदानीम् इन्द्रवज्रां पश्यामः अनुष्टुभनन्तरं साधारणतः एकादश अक्षराणां छन्दः बहु प्रसिद्धः इन्द्रवज्रा उपेन्द्रवज्रा तदनन्तरम् उपजातिवृत्तम् इति इन्द्रवज्रायाः लक्षणं दादाददादा तदनन्तरं यतिः दादाददादा तस्य लक्षणम् एवं भवति स्यादिन्द्रवज्रा इदितौ जगौघः स्यादिन्द्रवज्रा इदितौ जगौघः लक्षणानां विशेषः एवं भवति लक्षणानि तस्मिन्नेव छन्दसि भवन्ति येषां विवरणं ते कुर्वन्ति इदानीं तत् स्वीकृत्य भवन्तः लघुगुरु इति लिखन्ति चेत् एवमेव तिष्ठुप्छन्दसः प्रभेदः अथवा तिष्ठुच्छन्दस्सन्तर्गतं छन्दः किञ्च प्रभेदः नाम अनेकछन्दसाम् एकत्र गणं कृतं वा इति सन्देहः भवति खलु अतः उक्तवान् कदाचित् उपगणः भवति अत्र उपगणः नास्ति एकः एव छन्दः इन्द्रवज्रा उपेन्द्रवज्रा उपेन्द्रवज्रा नाम दददा प्रायः इन्द्रवज्रसदृशमेव अस्ति परन्तु प्रथमाक्षरे गुरोः स्थाने लघुः भवति अतः ददा उदाहरणम् इन्द्रवज्रस्य प्रायः अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौतो यनिधि विगाह्य स्थितः पृथिव्यामिव मानदण्डः इन्द्रवज्र उपेन्द्रवज्र इदानीं न स्मरामि उदाहरणं किमपि लिखितं वा परोपकाराय दुहन्ति गाव इति किञ्चन सुभाषितं वर्तते यदि इन्द्रवज्रा स्वीकुर्मश्चेत् पश्यतु प्रथमपादे यथा अस्ति द्वितीयपादेनापि तथैव भवितव्यं तृतीयेनापि तथैव चतुर्थेनापि तथैव एवं समानता अस्ति पथ्यानुष्टुभिः प्रथमतृतीयपादयोः समानता अस्ति द्वितीयचतुर्थयोः समानता अस्ति
उपेन्द्रवज्रायामपि सर्वत्र समानं सर्वा सर्वे पादाः समानाः सन्ति. उपजाति भद्रा नाम उपजातिः अस्ति, उपजातिवृत्तमिति बहु प्रख्यातं. तत्र प्रथमतृतीयपादयोः इन्द्रवज्रालक्षणं भवति, द्वितीयचतुष्टयोः उपेन्द्रवज्रालक्षणम्. एवं किं सर्वे सत्यं सत्यं तथा अस्ति चेत् परन्तु भवती उपेन्द्रवज्रायाः लक्षणं तु न उक्तवती वा? उपेन्द्रवज्रायाः लक्षणं स्यात् खलु? प्रथमम् इन्द्रवज्र इति मन्ये. वस्तुतः उपजातिः कति भवितुम् अर्हन्ति इदानीं भवान् वदतु. उपजातिः नाम पादचतुष्टयं वर्तते, त्रिष्टुभ् अस्ति, प्रत्येकेन पादेन इन्द्रवज्रया भवितव्यम् अथवा उपेन्द्रवज्रया भवितव्यं, कति भवितुम् अर्हन्ति? प्रथमपादे विकल्पद्वयं, द्वितीयपादे विकल्पद्वयं, अष्टोपजातिवृत्ताः वृत्तानि सन्ति. षोडश सन्ति. तासु भद्रा उपजातिः बहु प्रसिद्धा, अन्येपि भवितुम् अर्हन्ति एव. तदनन्तरं यत्र उदाहरणमस्ति तदेव प्रायः दर्शनं योग्यं भवेत्. एवं भद्रा उपजातिः इति उपजातिः अनेके भवितुम् अर्हन्ति. प्रायः न, किञ्च सर्वेषामपि परिचयः प्रायः भद्रायाः एव स्यात्. अतः प्रथमम् उपेन्द्रवज्रा अद्य मम वर्गः अस्ति, यतः केचन केषाञ्चन निमेषानन्तरं गच्छामि. अस्तु. तदनन्तरं वंशस्थं बहु सुलभम् अस्ति स्मर्तुं, लक्षणं स्मर्तुम्. इदानीं न लिखितवान्, प्रायः किञ्चन स्यात् कालिदासस्य काव्येषु. प्रायः अस्माभिः किं करणीयम्, अवशिष्टे समये एतस्य दर्शनं भवति एव, पश्चात् प्रेषयिष्यामि. किञ्चन अनुष्टुप् रचनायां किञ्चन प्रयोगः करणीयः. इदानीं स्मरामि पुस्तके तद् रघुवंशश्लोकम् अस्ति, श्लोकः अस्ति, जाया प्रतिग्राहितगन्धमाल्या सः श्लोकः उपजाति यथा भवत्या उक्तं तदेव सम्यक् स्यात्. किञ्च जाया इति लघुगुरु इति प्रारभ्यते. आम् अस्तु, इदानीं श्लोकरचनाय प्रयत्नं कुर्मः. मात्रछन्दसः एकस्यापि परिचयः न प्राप्तः. तत्र एकस्य परिचयः प्राप्तः, सर्वत्र षोडशमात्राः भवन्ति चेत् प्रसिद्धमेव अस्ति तत्. आर्या इति अन्यः बहु लोकप्रियः मालछन्दः वर्तते, तस्य लक्षणानि पश्चात् द्रष्टुं शक्यते. इदानीम् अनुष्टुप्रचनायां किञ्चन अभ्यासः. किं विषयं स्वीकुर्मः, कश्चन विचारो अस्ति वा कस्यचित्? श्लोकार्थं वा? आम्. मित्राणां मेलनं, मित्राणां मेलनं, मित्रातपे इति अहं विषयं चितवान्. मित्राणां मेलनं, मेलनं मित्रातपे. अस्तु. अतः इदानीं
केनचित् प्रारम्भः करणीयः, सर्वेभ्यः विचाराः अपेक्षिताः. अनुष्टुब् रचना इदानीं प्रथमं मित्राणां मेलनम् एतावत् तत्र पञ्चमे वर्णे कश्चित् पञ्चमे षष्ठे वर्णे अस्ति. इदानीम् अग्रे किं वक्तव्यं, केनचित् वक्तव्यं, गुरुणा भवितव्यं, तदनन्तरं किमपि अपि च तत्र इदानीम् अक्षरद्वयमेव इदानीम् अक्षरद्वयमेव वैशिष्ट्यम् अक्षरद्वयं तस्मिन् गुरुणा भवितुं मित्राणां मेलनम् अस्ति परन्तु अत्र गुरोः नष्टः भवति खलु. ओ अस्राम भद्रं भद्रं भिक्षा मित्राणां मेलनं भद्रं सम्यक् मित्रकार्यालये किन्तु इदानीं किम् अवशिष्टम् एकमेव अवशिष्टं वा कष्टम् इदानीं लघु आवश्यकं तदनन्तरं किमपि लघु तत्र अस्ति स्थापयतु पूर्वं यत् मित्रकार्यालये अस्तु अन्यत् तदा सर्वेभिः सर्वैः स्वीकृतं वा अथवा अन्या इत्यस्य परिवर्तनमपि कर्तुं शक्नुमः. प्रथमम् अन्यत् किमपि स्थापयित्वा तत्सर्वं किञ्चित् अग्रे इत्यस्य एतत् अपसारयित्वा अग्रे किञ्चित् पश्यामः. परन्तु एवमेव एवम् अस्तु सद्यं भवता गन्तव्यमपि अतः अद्य अद्य अस्तु ओ सन्धि करणीयं भवति तत्र सद्य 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 इदानीं मित्रातपात् किञ्चन रक्षणम् अभूत् इति वदन्तु. प्रथमं मित्र इति शब्दः भवतु सर्वत्र सौन्दर्याय भवति त्रासः मित्रैः सह जल्पनम् मित्रैः सह जल्पनमिति न भवति अतः इत्योपि अन्यत् मित्राणां मैत्रीवर्धनं किमपि मित्रमित्र अपि पुनः मैत्री सूर्यस्य ओ तत्र किम् अपेक्षते मित्रातपे मित्रशब्दस्य रक्षणमिति भवति खलु तत्र पञ्चमस्य अपेक्षते सः अर्थः न अवगतः मित्रातपे इति आतपे जानीमः तत्र मित्रातपे मित्रातपात् रक्षणं प्राप्तं रक्षा न किमपि भवतु भवान् अन्यत् वक्तुम् इच्छति चेत् तदेव लिखामि सूर्यस्य उल्लेखः भवति इदानीं भवतु सूर्यस्य उल्लेखः किञ्चन किन्तु अग्रे मित्र एव भवितव्यं भवतु यद् पथ्यानुष्टुप् मध्ये एव कुर्वन् अस्मः किं तत्र यस् यु लघु गुरु पञ्चमस्य पञ्चमं लघु सर्वत्र पञ्चमं लघु सर्वत्र षष्ठे षष्ठं गुरु षष्ठं द्विचतुर्थयो गुरु किं वदतु षष्ठं सर्वत्र पञ्चमं सर्वत्र पञ्चमं सर्वत्र सप्तमं सप्तमं
पंच षट सप्त सप्तमं तु सप्तमं प्रथम तृतीययो गुरुः इदानीम् किम् आवश्यकम् इति चिन्तयतु इदानीं पञ्चमाक्षरेण लघुना भवितव्यं तदनन्तरं गुरुः गुरुः तावदेव आवश्यकम् मित्रवारे मित्र मित्रातपरक्षणं मित्रवारे अद्य भानुवारः मित्रवासरे वारः वासरः भानुवारः भानुवासरः मित्रवारे मित्रातपरक्षणं गुरुः पञ्चमी पञ्चमी मित्रवारे मैत्रातपरक्षणं परन्तु परन्तु गुरुः आवश्यकं किल तत्र पञ्चमवारे मित्रवारे मित्र इति लिखामि वा न तत्र लघु एव आवश्यकं मित्र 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 तत्र मित्रवारे मितहासम् मितहासं नाम लघु गुरु अत्र च इति किमपि योजितुं शक्यते जलाप्नोतुं कुत्र भवितुम् इदानीं लघु आवश्यकी अस्तु एतवारि जलाप्नोतुं जलाप्नोतुं शब्देन समासः आप्नोतुमपि तत्र अव्ययपदं भवति किल अतः तस्य प्रायः समासः न करणीयः परन्तु जलम् आप्नोतुं तत्र समासः नास्ति यदि अत्र जलम् आप्नो परन्तु जलाप्नोतुं कर्तुं जलम् आप्नोतुं तत्र पञ्च अक्षराणि भवन्ति अतः एव जलाप्नोतुं नास्ति जलाप्नोतुमपि अत्र पूरितवान् इत्युक्ते
मित्रस्य इति प्रथमं लिखामि अग्रे भवतु मित्रस्य पूजनं जलाय इच्छामः इति मित्रस्य पूजनं जलाय तत्र मित्रतापः भवति अस्ति ततः रक्षणं प्राप्तुं जलम् आवश्यकम् अतः मित्रमेव पूजयामि तस्य तापात् रक्षणार्थम् अस्तु भवान् तद् इदानीं वक्तुं शक्नोति वा तदेव अहम् उक्तवान् अन्तिमं मित्रस्य पूजनं जलाय मित्रस्य पूजनम् आतपाधि इति आगतं तद् निष्कासितव्यं वा न न इदानीं सम्यक् वा मित्रस्य पूजनम् अस्तु किम् इच्छ जलाय परन्तु तत्र पञ्चमः पूजनं मित्रस्य पूजनं चत्वारि पञ्च षट् ज सप्त अष्ट अक्षरद्वयमेव अस्ति जलाय जलेन अस्तु विषयः कः इति भवतः प्रश्नः आसीत् मित्राणां मेलनम् एक मित्र इदानीम् अवगतं तत्र मित्रातपि मित्राणां मेलनम् इत्येव प्रसङ्गः अस्ति तद्विषये अनुष्टुभिः पद्यं रचनीयम् तत्र पूजनम् इत्यस्य स्थाने अर्चनां यदि करोति मित्रस्य अर्चनं जला किं जलाय जलेन तापाधि इत्यस्य अनुवर्तनं न भवति जलेन न जल जलाय अहं पूजनं करोमि इदानीम् आतपः अस्ति जलम् इच्छामि अतः मित्रस्य एव पूजनं करोमि जलम् तस्य एव ताप मित्रवारे तु ताप अत्र मित्रस्य यदि सूर्यस्य एव मित्रं याचे अहं जलम् इदानीम् एतावत् पठामः मित्राणां मेलनं भद्रं मित्रकार्यालये सद्यः मित्रवारेणुतापाद्धि मित्रस्य मेलनं वरम् मित्रस्य मेलनं वरं परन्तु तदेव मित्राणां मेलनं भद्रं मित्रस्य मेलनं अस्तु केवलं शक्नुमः किन्तु पूर्वम् उक्तं नास्ति अतः सम्यक् इदानीं भवद्भिः प्रथमश्लोकः रचितः सर्टिफिकेट् किमपि भवान् ददाति प्रमाणपत्रम् इत्यादयः सर्वं मुद्रणमस्ति मुद्रितमस्ति सर्वेभ्यः प्रेषयति तदेव पूर्वमेव वक्तव्यं सम्यक् चिन्तयित्वा किमपि पञ्चजनाः मिलित्वा एतादृश इदानीम् ई पत्रेषु इदानीं किञ्चित् जानीमः तर्हि एतावदेव छन्दसि एव लेखनम् इदानीं स्टेक्स् अधिकम् अभवत् यदा ईमेल् आगच्छति चेत् किमपि पद्यरूपेण न उत्तरं ददाति चेत् तत्र न कोऽपि पठति पद्यरूपेण कृपया उत्तरं मा ददातु वस्तुतः अत्र पश्यन्तु भवद्भिः न केवलं पद्यं रचितं काव्यमपि रचितं किञ्च तत्र वक्रोक्तिः अस्ति अलङ्कारः शब्दालङ्कारो वर्तते तदनन्तरं मित्रस्य अर्थद्वये प्रयोगः अस्ति अतः काव्यं रचितं अन्ते इदानीं किञ्चित् एव उक्त्वा समापयामि अवशिष्टं किमासीत् अस्तु एवं भवन्तः प्रदर्शनं कृतवन्तः
पद्यरचनायां भिन्नभिन्न आश्वाः भवन्ति एवम् अहं विषयम् उक्तवान् भवन्तः पद्यं रचितवन्तः भिन्नभिन्न आह्वाः इत्युक्ते चेञ्ज् प्रसङ्गाः भवन्ति समस्याः भवन्ति समस्यापूर्तिः इति कथयन्ति किमपि विचित्रं वदन्ति अहम् उदाहरणं दर्शयामि श्लोकस्य एकं पादं ददाति कश्चित् श्लोकस्य एकं पादं दत्त्वा पृच्छति अन्यस्य त्रयस्य पादस्य अन्यपादत्रयस्य पूरणं करोतु इति यदि सः दत्तः पादः किञ्चिद् निरर्थकं वा विचित्रमस्ति तर्हि तत्र समस्या वर्तते उदाहरणाय शक्रं तक्रं शक्रस्य दुर्लभम् तक्रं शक्रस्य दुर्लभम् अस्य पादपू पद्यपूरणं समस्यापूर्तिः करोतु इति सा एका एका आह्वा तक्रं जानामि शक्रं शक्रः इन्द्र एवम् उदाहरणाय तैलं लभन्ते सिकतासु केचित् इति अद्य अत्र पद्यपूर्तिः अस्ति समस्या कापि अधिकम् अधिका नास्ति तादृशी समस्यापूर्तिः बहु अस्य कृते भवताम् अभ्यासार्थम् एतत् गणं बहु समीचीनमस्ति मम इच्छा अस्ति भवन्तः सर्वे तत्र पद्यानि विलिख्य सर्वान् मोदयन्तु अभ्यासमपि प्राप्नोतु तद्विहाय चिक्रोडभक्तिः पुलिनेन सेवा अत्रापि समस्या नास्ति वस्तुतः अमेरिकायां कथमार्यवर्त किम् एवमेव किमपि लिखन्ति वा तत्र अनन्तरं पूर्णं कुर्वन्तु इति एवं गणे अस्ति वा किमपि मनसि स्फुरति परन्तु तत्र यत् भवत्या दत्तं पादं कस्मिंश्चित् छन्दसि भवितव्यं खलु तत्र किञ्चन किञ्चन क्लेशः अस्ति तथा किञ्चन विषये यत्किमपि लिखति निश्चयेन कस्मिन्नपि छन्दसि भवति किल न न तथा प्रसिद्धछन्दस् नाम सर्वेषु माधुर्यं न भवति ओ 256 वर्तन्ते एकं स्वीकृत्य अहं प्रायः कदा बहुषु न भवति माधुर्यं श्रवणमाधुर्यं तथा प्रसङ्गस्य सम्यक् तथा उचितम् औचित्यं न भवेत् एवं चक्रं चक्रस्य दुर्लभम् इति सूचितं तद्विहाय अन्याः अपि भवन्ति दत्तपदी इति भवन्तः दृष्टवन्तः पदं ओ एकं पदं ददामि तस्य प्रयोजनेन भवद्भिः पद्यस्य पूरणं करणीयं तादृशं कर्तुं शक्यते तद्विहाय चित्रबन्धः इति बहु कठिनः इति एतावत् न प्रयत्नं कृतवान् अतः एव कठिनम् इति वदामि परन्तु न कठिनं स्यात् चित्रस्य आधारेण कस्मिंश्चित् छन्दसि रचनीयं परन्तु तत्र केषुचित् स्थानेषु सैव अक्षरेण तेनैव अक्षरेण भवितव्यम् उदाहरणाय अक्षराणां विन्यासम् एवं कुर्वन्ति कश्चित् देवं लिखति अत्र सर्वत्र अक्षराणि भवन्ति परन्तु अत्र यः अक्षरः भवति क इति भवति चेत् क कविमहोदयोक्तवान् तदनन्तरं पुनः क इत्यनेन भवितव्यम् तादृशः समस्या तादृशी समस्या भवितुमर्हति केचन जनाः साक्षात् कुर्वन्ति नाम अधिकं समयम् अस्वीकृत्य साक्षात् आशु कवितां एवं रचितुं समर्थाः सन्ति आं पादपूरणे निपातानाम् उदाहरणाय अत्र नु इति भवन्तः दृष्टवन्तः निपातानां बहु प्रयोजनमस्ति अतः पद्यरचनायां भवतां बहु लाभाय भवेत् चितु वैः इत्यादि वाल्मीकिना अपि कृतम् अस्माभिरेव इति न परन्तु केवलं चितुवैः इति वदामश्चेत् तावत् सम्यक् न भवति
संस्कृते भिन्न भिन्न छन्दांसि सन्ति तत्र भवत्सु प्रश्नः भवेत् कस्य छन्दसः सौलभ्यम् अस्ति इति संस्कृतं गुरु गुरुबहुलभाषा अस्ति नाम किमपि अक्षरं स्वीकरोतु साधारणतः तस्मिन् गुरवः अधिकाः एव भवन्ति अतः यस्मिन् छन्दसि गुरूणाम् आधिक्यम् अस्ति तत् साधारणतया सुलभतरं भवति तत् स्वीकृत्य भवन्तः सुलभरीत्या प्रतिपूर्णं कर्तुं शक्नुवन्ति इति अन्ते अवशिष्टः बहु प्रसिद्धाः छन्दांसि प्रसिद्धानि छन्दांसि वर्तन्ते इन्द्रवज्रा उपेन्द्रवज्रा अनुष्टुब् इति उक्तवान् तद्विहाय वसन्ततिलका तोटकं भवशङ्करदेशिकवै शरणम् इति अस्ति खलु तद् तदनन्तरं द्रुतविलम्बितं बहु नाट्यस्य विवरणाय बहु उचितमस्ति तोटकमपि किञ्चित् तथैव तददा इति भवति अतः तस्य तस्मिन् प्रसङ्गे उपयोगः भवति वसन्ततिलकायाः सौन्दर्यविवरणे बहु औचित्यं भवति मन्दाक्रान्त इति भवति सप्तदश अक्षरस्य वृत्तं तस्य दुःखस्य प्रकटने समीपति तदनन्तरं मेघसन्देशे प्रायः उपयुज्येत इति मम कल्पनमस्ति समीपजनार्थार्जुनीय भवति मन्दाकान्त एवं तथा शार्दूलविक्रीडितं भवति नवदश सन्ति इति मन्ये ततोपि अधिकं श्रद्धरः स्यात् एकविंशतिः एवं भवन्ति तद्विहाय मात्रछन्दसु प्रसिद्धा आर्या इति भवति तत्रापि बहु स्वातन्त्र्यं वर्तते किञ्चित् अवधानं दत्वा सुलभरीत्या रचितुं शक्नुमः एव साधारणतः मात्रछन्दसां किञ्चित् सौलभ्यम् अधिकं भवति तेषां सर्वेषां सूचिः मया कृता भवद्भ्यः उपयोगाय स्यात् इति प्रेषयिष्यामि पश्चात् इदानीं समापयामः कश्चित् प्रश्नः अस्ति वा कस्यचित् कस्मिंश्चित् विषये अस्ति छन्दसः विषये न परन्तु भवान् सर्वेषां कृते न प्रेषितवान् वा भवतः भाषणमस्ति अहं बहु पूर्वं प्रेषितवान् घातप्रदेशीयशिक्षकगणाय च तथा घातप्रदेशीय कार्यकर्तृगणाय तेन न प्राप्तं तत्र के के सन्ति इति अहं न जानामि परन्तु अद्य अस्ति इति अनन्तरं सः गणः बहु लघु अभवत् तत्र किञ्च तत्र अहम् उक्तवान् येषाम् आसक्तिरस्ति कृपया मत् सम्पर्कं कुर्वन्तु अहं कुत्र भवति इति वक्ष्यामि इति उक्तवान् केवलं भवन्तः एव अयमपि अद्य एव ज्ञातवान् परन्तु अन्ये सर्वे आसक्तिरस्ति इति उक्तवन्तः अतः तेभ्यः एव प्रेषितवान् परन्तु किम् अस्ति कदा कदापि समयानुसारमपि आसक्तिः अनन्तरम् आगच्छेयुः इति तस्मिन् समये तेषां कृते तत्र अनुकूलता न स्यात् परन्तु अन्यस्मिन् दिने कदापि भवति चेत् हा अहम् एवमपि उक्तवान् प्रथमम् एकस्मिन् दिने आसीत् तदनन्तरम् अस्मिन् दिने न भवितुमर्हति संस्कृतभारत्याः केन्द्रं मेलनमस्ति कावलीयाः निमित्तम् इति ते उक्तवन्तः तदनन्तरम् अहम् उक्तवान् कदा भवति इति सूचयिष्यामि उत्सम्पर्कं कुर्वन्तु इति उक्तवान् तदनन्तरं केचन एव आसक्तिं प्रकटितवन्तः प्रायः तेषां प्रतिदर्शनायाम् आसक्तिः नास्ति अतः भवति यदि अग्रे भवत्याः स्यात् खलु पर्याय न अहं चिन्तयन्ती अस्मि यदि जनाः अधिकाः न